अत्र पुनः इदानीम् अहं स्मरामि, यतोहि किमपि व्यवधानं यन्त्रे आगतं। तत्र भवन्तः शृण्वन्तु। दीक्षितेन किमुक्तं, नियतोपस्थितकः प्रातिपदिकार्थः इति दीक्षितेन अङ्गीकृतः। तत्र नियतोपस्थितकः प्रातिपदिकार्थः इति मतस्वीकारे द्रोणो व्रीहिः इत्यादौ द्रोणशब्दात् प्रथमा सिद्धा। कथं सिद्धा? द्रोण द्रोणत्वपुंस्त्वं परिमाणत्वेन परिमाणं नैयत्तेन भासते, न कदाचित् प्रातिपदिकं द्रोण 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 द्रोणत्वं पुंस्त्वं परिमाणत्वेन च परिमाणं न व्यभिचरति। अतः सर्वथा तस्य भानस्य सत्त्वात् प्रातिपदिकार्थे प्रथमा सिद्धैव किमर्थं परिमाणग्रहणं? तदा दीक्षितस्तावत् कथयति परिमाणार्थे प्रथमा इति विधानाय तत्र परिमाणग्रहणं, येन द्रोणरूपं यत् परिमाणं तत्परिच्छिन्नो व्रीहिः इति द्रोणो व्रीहिः इति वाक्यात् बोधः यथा स्यात् तदर्थमिति इति दीक्षितस्य आशयः। तादृशम् आशयं स्वीकृत्य नागेशभट्टः दीक्षितं खण्डयति। सः कथयति नागेशभट्टः, इदं मतं मह्यं न रोचते। कथं? यदि परिमाणार्थे प्रथमा स्यात् तदा बहूनि दूषणानि सन्ति, शैल्याश्च विरोधः। तर्हि ह्यः पूर्वस्मिन् दिने अनेकानि दूषणानि मया उपस्थापितानि, किन्तु शैलीविरोधः। शैलीविरोधः कथं? स्वभावविरोधः। शैलीविरोधः इत्यस्य अर्थः सन्दर्भविरोधः, ग्रन्थसन्दर्भविरोधः। दीक्षितस्य ग्रन्थसन्दर्भः कीदृशः वर्तते यत् सन्दर्भविरोधः। दीक्षितः कथयति यत् यथा तटः तटी तटम् इत्यादिषु लिङ्गस्य आधिक्यस्य सत्त्वात् तत्र प्रथमा प्रातिपदिकार्थमात्रे न प्राप्ता तदर्थं लिङ्गग्रहणं, तथैव द्रोणशब्दात् तत्र परिमाणस्य अधिकस्य सत्त्वे अथवा नैयत्येन परिमाणस्य भासमाने जाते तत्र प्रातिपदिकार्थे प्रथमा चेत् सिद्धा तदा सर्वत्र कृष्णः स्त्रीज्ञानम् इत्यादिषु प्रातिपदिकार्थमात्रे, तटः तटी इत्यादिषु प्रातिपदिकार्थमात्रे अत्र शैली भिन्ना जाता, यत् परिमाणार्थे न तु प्रातिपदिकार्थे। तदा नागेशः कथयति यदि प्रवृत्तिनिमित्त तदाश्रयरूपस्य अर्थस्य प्रातिपदिकार्थपदेन ग्रहणं स्यात् तदा द्रोणशब्दात् प्रथमा न प्राप्ता। यथा कृष्णः स्त्रीः ज्ञानम् इत्यत्र प्रवृत्तिनिमित्त तदाश्रयात् रिक्तस्य पुंस्त्वादेः अधिकस्य सत्त्वात् तत्र कृष्णः स्त्री ज्ञानं तटा तटी तटम् इत्यादिषु नागेश मते यथा प्रथमा न प्राप्ता तदर्थं लिङ्गग्रहणं सूत्रे कृतं, तथैव तदवत् सन्दर्भः प्रचलति, तदवत् द्रोणशब्दात् प्रवृत्तिनिमित्त तदाश्रयात् रिक्तस्य द्रोण द्रोणत्व पुंस्त्वात् रिक्तस्य परिमाणत्वेन परिमाणस्य अधिकस्य सत्त्वात् तत्र प्रातिपदिकार्थमात्रे नागेशमते प्रथमा द्रोणशब्दात् न प्राप्ता। अतः यथा लिङ्गाधिक्ये न प्राप्ता तथैव परिमाणाधिक्येपि न प्राप्ता, यथा लिङ्गग्रहणं सूत्रे तथा परिमाणग्रहणम्। अतः सन्दर्भविरोधः क्वचिदपि नास्ति। अतः परिमाणग्रहण सामर्थ्यात् द्रोणशब्दात् प्रातिपदिकार्थे प्रथमा कर्तव्या। अतएव महाभाष्यकृता उक्तं यत् परिमाणमात्रस्य उदाहरणं द्रोणः खारी आढकमिति। द्रोणो व्रीहि इत्याकारकम् उदाहरणं नागेशः कथयति क्वचिदपि भाष्ये नैवागतम्। महाभाष्ये उदाहरणं किम्? उच्चैः नीचैः स्त्रीलिङ्गग्रहणस्य तटः तटी तटं स्त्री पुमान् नपुंसकं द्रोणः खारी आढकम् एकः द्वौ बहवः एतानि उदाहरणानि सन्ति। क्वचिदपि द्रोणो व्रीहिः इत्याकारकम् उदाहरणं नास्ति। अतः दीक्षितस्य मतं मह्यं न रोचते इति नागेशस्य अभिप्रायः। अतएव दीक्षितं प्रति नागेशः कथयति मूलोक्तं न युक्तं। नागेशः इदानीं द्रष्टव्यः, शेखरग्रन्थः द्रष्टव्यः। कथयति मूलोक्तं तु न युक्तं। दीक्षितेन मूले यदुक्तं परिमाणार्थे प्रथमा इत्यस्मिन् विषये दीक्षितेन यदुक्तं तन्न युक्तं। कथं? द्रोणो व्रीहिम् आनय इति वाक्यस्यापि प्रामाण्यापत्ते। इदमपि वाक्यं साधु भविष्यति। कथं? दीक्षितमते मनमते द्रोणो व्रीहि आनय इति वाक्यम असाधु। यथा नीलो घटम आनय इत्याकारकं वाक्यम असाधु, तथैव मनमते द्रोणः व्रीहिम् आनय इत्याकारकं वाक्यम असाधु। किन्तु दीक्षितमते इदं वाक्यं साधु भविष्यति। कथं? भवन्तः इदानीं शृण्वन्तु। अभेदसम्बन्धेन शाब्दबोधं प्रति समानविभक्तिकपदानां समभिव्यवहारः कारणं भवति। समानविभक्तिकपदानि कारणत्वेन अङ्गीकृतानि भवन्ति कुत्र? यत्र अभेदसम्बन्धेन शाब्दबोधस्माभिः निश्चीयते, क्रियते, विवक्षिते तादृशे शाब्दबोधे। तर्हि अभेदसम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति समानविभक्तिकपदसमभिव्यवहारः, समानविभक्तिकं पदं तत्र कारणं भवति। पदं नाम पदार्थोपस्थितिः इति। तर्हि समानविभक्तिकपदजन्यपदार्थोपस्थितिः कारणमिति कृत्वा कुत्र भवति समानविभक्तिकपदजन्यपदार्थोपस्थितिः कारणम्? अभेदसम्बन्धेन शाब्दबोधं। भेदसम्बन्धेन समानविभक्तिकपदसमभिव्यवहारः कारणं नास्ति। अतएव राज्ञः पुरुषः अत्र भेदसम्बन्धेन शाब्दबोधः। राजविशिष्टः पुरुषः, राजनिरूपितं यत्स्वत्वं तदवान् पुरुषः। अत्र स्वत्वसम्बन्धेन भेदसम्बन्धेन शाब्दबोधः राज्ञः पुरुषः इति वाक्ये विवक्षितः। तादृशे विवक्षिते शाब्दबोधे समानविभक्तिकपदसमभिव्यवहारः तत्र कारणं नास्ति। समानविभक्तिकपदजन्यपदार्थोपस्थितिः कारणं नास्ति। अतएव विभिन्नविभक्तिकपदजन्यपदार्थोपस्थितिः कारणम्। अतः तत्र द्रोणो व्रीहिः यथा राज्ञः पुरुषः इत्यत्र भेदसम्बन्धेन शाब्दबोधः विभिन्नविभक्तिपदजन्यपदार्थोपस्थितिः कारणं, तथैव द्रोणो व्रीहिः इत्यत्रापि भेदसम्बन्धेन शाब्दबोधः, न भेदसम्बन्धेन दीक्षितमते। केन सम्बन्धेन? द्रोणपदार्थस्य व्रीहिपदार्थेन साकं सम्बन्धेन परिच्छेदकभावसंसर्गेण तत्र शाब्दबोधः विवक्षितः। यदि परिच्छेदकभावसंसर्गेण शाब्दबोधः विवक्षितः तो तादृशे शाब्दबोधे विवक्षिते समानविभक्तिकपदजन्यपदार्थोपस्थितिः कारणं नास्ति। यदि समानविभक्तिकपदजन्यपदार्थोपस्थितिः न कारणं भेदसम्बन्धेन, तदा विभिन्नविभक्तिकपदघटितं वाक्यमपि साधु भविष्यति यथा राज्ञः पुरुषः। अतः द्रोणः इति प्रथमान्तं, व्रीहिम् आनय इति द्वितीयान्तं, विभिन्नविभक्तिकपदजन्यपदार्थोपस्थितौ सत्यां विभिन्नविभक्तिकपदघटितवाक्यस्यापि तत्र साधुत्वापत्तिः। अतः द्रोणो व्रीहिम् आनय इति वाक्यं दीक्षितमते भविष्यति। इदं वाक्यं यथा नीलः घटमानय इति वाक्यं न भवति, तथैव द्रोणः व्रीहिम् आनय इति वाक्यं लोकव्यवहारे क्वचिदपि प्रसिद्धं प्रचलितं नास्ति, किन्तु इदानीं दीक्षितमते भविष्यति। अतः परिमाणविषये दीक्षितस्य यो हि अभिप्रायः, दीक्षितस्य यत् तात्पर्यं परिच्छेदकभावान्वयस्वरूपं तात्पर्यं यदस्ति तत् समीचीनं नास्ति इति नागेशः इदानीं कथयति। अतः मूलोक्तं न युक्तं द्रोणः व्रीहिमाने इति वाक्यस्य प्रामाण्यापत्ते। किञ्च नागेशः कथयति, यदि परिमाणार्थे प्रथमा द्रोणरूपं यत्परिमाणम् एवं भूतः शाब्दबोधः अङ्गीक्रियते, तदा तिङ् समानाधिकरणे प्रथमा इति वार्तिकेन साकं दीक्षितस्य विरोधः। वार्तिककारः कथयति प्रथमा कस्मिन्नर्थे आगच्छति? तिङ् समानाधिकरणे। तिङ् सामानाधिकरण्यं नाम तिङ् वाच्यकारकवाचित्वं तिङ् सामानाधिकरण्यं। तिङ् वाच्यं यत्कारकं तादृशकारकवाचिनी तावत् प्रथमा भवति। यथा चैत्रः पचति इत्यत्र तिङ् वाच्यकारकवाचित्वं चैत्रपदोत्तर प्रथमायाम् अस्ति। कथम्? इदानीं समन्वयः श्रोतव्यः। चैत्रः पचति इत्यत्र पच धातुत्तर यः तिङ् प्रत्ययः तस्य तिङ् प्रत्ययस्य अर्थः कर्तृकारकं। कर्तृकारकं कर्ता इति, आश्रयः कर्ता इति, तदेव तादृशम् एव कर्तृत्वं कर्तृत्वभूतम् अर्थम् इदानीं चैत्रपदोत्तर प्रथमा वक्ति। तस्मात् अतएव चैत्रपदार्थस्य आख्यातार्थेन कर्त्रा सह अभेदान्वयः। अतः तिङ् चैत्रः पचति इत्यत्र तिङ् वाच्यं यत् कारकं कर्तृकारकं तदेव कर्तृकारकं चैत्रपदोत्तर प्रथमायाः अर्थः। अतः तिङ् वाच्यकारकवाचित्वरूप सामानाधिकरण्यं तिङ् समानाधिकरणे प्रथमा इति वार्तिकं संगच्छते। किन्तु द्रोणशब्दात् यदि परिमाणार्थे प्रथमा आगमिष्यति तदा द्रोणः भवति इत्यादौ भूधातुत्वर्तिङ् प्रत्ययस्य अर्थः कर्ता, किन्तु स एव कर्ता द्रोणो भवति इत्यत्र द्रोणपदोत्तरप्रथमायाः नास्ति। द्रोणपदोत्तरप्रथमायाः अर्थः परिमाणभूतः अर्थः, अतः तिङ्वाच्यकारकवाचित्वं नास्ति। अतः तिङ्वाच्यकारकवाचित्व रूपस्य अर्थस्य अभावात् तिङ् समानाधिकरणे प्रथमा परिमाणार्थे प्रथमा इति मते तावद् वार्तिकेन साकं वार्तिककारेण साकं दीक्षितस्य विरोधः। अतः तिङ् समानाधिकरणे प्रथमा इति वार्तिकविरोधात् द्रोणः व्रीहिम् आनयति वाक्यस्य प्रामाण्यापत्तेः सत्त्वात् तत्र परिमाणार्थे प्रथमा एवं भूतं मतं दीक्षितस्य नाभ्युपीयते इति नागेशस्य हार्दम् इति परिमाण विषये नागेशेन चर्चा कृता। तस्मान् नागेशः कथयति प्रातिपदिकार्थ द्रोण शब्दात् प्रथमा नैव प्राप्ता, द्रोण द्रोणत्व पुंस्त्वा द्रोण द्रोणत्वातिरिक्तस्य परिमाणत्वेन परिमाणस्य प्रवृत्ति निमित्त तदाश्रयातिरिक्तस्य द्रोण द्रोणत्व भूतरूप एवं द्रोण द्रोणत्वार्थातिरिक्तार्थस्य सत्त्वात् तत्र प्रथमा न प्राप्ता, तदर्थं परिमाणग्रहणम्। अतः परिमाणग्रहण सामर्थ्यात् द्रोण शब्दात् प्रातिपदिकार्थे प्रथमा न तु परिमाणार्थे इति नागेशस्य इदं तावत् तात्पर्यम्। एतावत् तात्पर्य कथनानन्तरं दीक्षितमतस्य खण्डनानन्तरं नागेशः इदानीं पुनः तावत् अग्रे कथयति। किञ्च, किञ्च इति शब्देन भवन्तः ग्रन्थः द्रष्टव्यः। किञ्च इति शब्देन नागेशः कथयति तिङ् समानाधिकरणे प्रथमा इति वार्तिकैक एकवाक्यतया भेदान्वये द्रोणो व्रीहि इत्यनिष्टम्। तिङ् समानाधिकरणे प्रथमा इति वार्तिकैकवाक्यतया तिङ् समानाधिकरणे प्रथमा इति वार्तिकस्य प्रातिपदिकार्थे प्रथमा इति वाक्येन तावद् एकवाक्यतया अन्वयः भवति। तिङ् समानाधिकरणे प्रथमा इति वाक्यस्य यो हि अर्थः स एव अर्थः प्रातिपदिकार्थे प्रथमा इत्यस्य। यदि एवं भूतः अर्थः नाङ्गीक्रियते, परिमाणग्रहण सामर्थ्यात् प्रातिपदिकार्थे प्रथमा नाङ्गीक्रियते, अपि तु परिमाणार्थे प्रथमां स्वीकृत्य भेदान्वयः स्वीक्रियते, परिच्छेद परिच्छेदक भावेन अन्वयः स्वीक्रियते, तदा द्रोणो व्रीहिः इत्यपि वाक्यम् असाधु एव। कथं तिङ् समानाधिकरणे प्रथमा इति वाक्यस्य वार्तिकस्य प्रातिपदिकार्थे प्रथमा इति वाक्येन साकम् एकवाक्यतया अन्वयः। अतः प्रातिपदिकार्थे प्रथमा इति अर्थे यदि प्रथमा नागच्छति परिमाणग्रहणात् तावत् तिङ् समानाधिकरणे प्रथमा इति वार्तिकेन साकम् एकवाक्यतया अन्वितं यद् वार्तिकं भवति तद् वार्तिकेन साकं विरोधः। अतः भेदान्वयेन द्रोणो व्रीहिः इत्याकारकं वाक्यं यद् दीक्षितेन अङ्गीकृतं तद् वाक्यं समीचीनं नास्ति। अतएव नागेशभट्टः कथयति तिङ् समानाधिकरणे प्रथमा इति वार्तिकेन एकवाक्यतया सूत्रार्थे अन्वये कृते भेदान्वये द्रोणरूपं यत् परिमाणं तत्परिच्छिन्नो व्रीहि इत्याकारक भेदान्वये परिच्छेद परिच्छेदक भावेन व्रीहौ अन्वये स्वीकृते द्रोणो व्रीहिः इत्यनिष्टम्। द्रोणो व्रीहि इत्याकारकं वाक्यम् अनिष्टम्। अतः परिमाणार्थे प्रथमा नाङ्गीकर्तव्या, अपितु परिमाणग्रहण सामर्थ्यात् प्रातिपदिकार्थे स्वार्थे प्रथमा अंगीकर्तव्या इति नागेशाभिप्रायः। अग्रे नागेशः पुनः कथयति अग्रिमे यः ग्रन्थः नागेशस्य वर्तते न च इति शब्देन, न च शब्देन यः ग्रन्थः नागेशेन उपस्थापितः सः ग्रन्थः इदानीं किं कथयति? सः ग्रन्थः इदानीं नागेशेन उद्धृतः केवलं कैयटस्य मतं खण्डयितुं। कैयटेन परिमाणग्रहणस्य अन्यत् उदाहरणं दत्तं। कैयटस्य मतं परिमाणग्रहणे भिन्नमासीत्। इदानीं दीक्षितमतं खण्डयित्वा कैयटमतं खण्डयितुम् इदानीं नागेशः चेष्टते। अतः दीक्षितस्य यद् उपजीव्यं भवति कदाचित् कुत्रचित् तद् उपजीव्यम् इदानीं नागेशः खण्डयति। सः कथयति कैयटेन परिमाणग्रहणस्य किमपि परिमाणविषये किमप्यपूर्वं कैयटेन उक्तं। किमुक्तं? कैयटः कथयति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे परिमाणपदस्य अर्थद्वयम्। एकम् अर्थं गृहीत्वा दीक्षितेन उक्तं तत् खण्डितम्, अपरम् अर्थं गृहीत्वा कैयटेन तावत् उच्यते तमपि तदपि खण्डयति। कैयटेन किम् उक्तं तत्र अत्र विषये? कैयटेन उक्तं परिमाणशब्दस्य अर्थद्वयं शृण्वन्तु भवन्तः। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र परिमाणशब्दस्य अर्थद्वयं, द्वौ अर्थौ वर्तेते। कश्च कश्च अर्थः? यदि परिमाणशब्दः करणलुडन्तः तदा परिच्छेदकपरः, यदि परिमाणशब्दः कर्मलुडन्तः तदा परिच्छेद्यपरः परिमेयपरः। अर्थद्वयं व्युत्पत्तिभेदेन। कर्मव्युत्पत्तौ परिच्छेद्यः अर्थः, परिमेयः अर्थः। करणव्युत्पत्तौ परिमाणशब्दस्य परिच्छेदकः अर्थः। परिमीयते अनेन परिमाणं परिच्छेदकपरः, परिमीयते असौ परिमीयते यत् तत् परिमाणम् इति कर्मव्युत्पत्त्या परिच्छेद्यपरः इति कैयटेन उक्तम्। तर्हि परिच्छेद्यभूतम् अर्थं गृहीत्वा इदानीं कैयटमतं कैयटेन यदुपस्थापितं तत् तन्मतं खण्डयति। सः कथयति कैयटेन किम् उक्तम् इदानीं द्रष्टव्यम्। कैयटे बीजं किमासीत् मया उपस्थापितं, कर्मव्युत्पत्तिः करणव्युत्पत्तिश्च। करणव्युत्पत्त्या परिच्छेदकपरः, कर्मव्युत्पत्त्या परिच्छेद्यपरः। तर्हि कर्मव्युत्पत्त्या कथं कैयटेन तावद् उच्यते इदानीं ग्रन्थः द्रष्टव्यः। अक्षरशः आनुपूर्वी ग्रन्थः नागेशेन कैयटस्य अत्र उपस्थापितः। तत्र कैयटः कथयति न च इत्यस्य अन्वयः वाच्यम् इत्यत्र वर्तते। न च वाच्यं, किन्न वाच्यं? सः कथयति यदा मे द्रोणादीनां वृत्तिः, मे इत्यस्य अर्थः परिमेये परिच्छेद्ये, यदि परिच्छेद्ये परिमेये द्रोणादिपदानां वृत्तिः तर्हि द्रोणादिपदानां परिमेये वृत्तिः कथं भविष्यति? परिच्छेद्ये द्रोणादिपदं कथं द्रोणादिपदस्य वृत्तिः भविष्यति? द्रोणादिपदानां परिच्छेदके वृत्तिः, द्रोणादिपदस्य परिच्छेदके वृत्तिः न परिच्छेद्ये कथं परिच्छेद्ये वृत्तिः? कथं कैयटेनोक्तं द्रोणादिपदानां परिमेये वृत्तिः? कर्म व्युत्पत्त्या कैयटेनोक्तं परिमीयते परिच्छिद्यते परिमीयते अनेन परिमीयते असौ यत् तत् परिमाणम् इति कर्म व्युत्पत्तिः यदा अङ्गीक्रियते तदा परिमाणशब्दस्य अर्थः परिमेये, अतः परिमाणपदं परिमेये तावत् सक्तम्, अतः परिमाणपदस्य परिमेये वृत्तिः इति कर्म व्युत्पत्त्या इदानीं कैयटेनोक्तं यदा मे परिमेये द्रोणादिपदानां वृत्तिः तदा तदा किं भविष्यति? तस्य अनेकत्वेन द्रष्टव्यः। परिमेयाः अनेके भवन्ति, क्वचित् व्रीहिः, क्वचित् गोधूमः, क्वचित् चणकः, क्वचित् अन्यत् किमपि द्रव्यं, नानाविधाः परिमेयाः सन्ति, अनेके परिमेयाः सन्ति। यदा द्रोणो व्रीहिः इत्यत्र द्रोणशब्देन व्रीहिरूपः परिमेयः उच्यते, यतः द्रोणादिपदानां परिमेये वृत्तिः। यदि द्रोणादिपदानां परिच्छेद्ये वृत्तिः, क्वचित् परिच्छेद्यः व्रीहिः, क्वचित् परिच्छेद्यः गोधूमः, क्वचित् परिच्छेद्यः चणकः। अतः नीतोपस्थितकत्व प्रातिपदिकार्थत्वपक्षे तत्र नियता नैयत्येन न परिमेयः क्वचित् भासते। यदि द्रोणशब्देन व्रीहिः भासते तदा चणकः न भासते, यदि द्रोणशब्देन चणकः भासते तदा गोधूमः न भासते। अतः कस्यापि अर्थस्य व्रीहादेः चणकादेः परिमेयादेः कस्याप्यर्थस्य नैयत्येन अभासमानत्वात् तत्र द्रोणपदात् प्रथमा न प्राप्ता, आखारीपदात् प्रथमा न प्राप्ता, तदर्थं परिमाणग्रहणम् इति कैयटेनोक्तम्। प्रातिपदिकार्थे प्रथमा न प्राप्ता, कथं? नैयत्येन। कथमिति? नैयत्येन नीतोपस्थितिकस्य अर्थस्य सर्वथा अभावात्। द्रोणशब्देन यदि व्रीहि अर्थः आगच्छति तदा चणकः न, सर्वत्र व्यभिचारः। यथा चालनीयन्यायेन तटादिषु लिङ्गादेः नैयत्येन भानं न भवति, चालनीयन्यायेन सर्वस्यापि लिङ्गस्य व्यभिचारः। तथैव चालनीयन्यायेन यदा द्रोणशब्दात् व्रीहिः आगच्छति परिच्छेद्यः तदा चणको नागच्छति, चणकश्चेत् व्रीहिः नागच्छति, अतः सर्वत्र व्यभिचारः। व्यभिचारस्य सत्त्वात् नैयत्येन अभासमानत्वात् द्रोणादिशब्देभ्यः प्रथमा न प्राप्ता, ततः द्रोणादिशब्दात् प्रथमा यथा आगच्छेत् तदा तदर्थं परिमाणग्रहणं कर्तव्यम् इति कैयटेन सर्वथा प्रतिपादितम्। अतः कैयटेन यत् प्रतिपादितं तदा इदानीं नागेशः कथयति न वाच्यं, किन्तु पङ्क्तिः द्रष्टव्या। अस्यां पङ्क्तौ महान् तत्र कोलाहलः वर्तते, यतोहि पङ्क्तीनाम् अन्वये महान् क्लेशः। गुरुचरणैः किमुपदिष्टम् अस्यां पङ्क्तौ इदानीं द्रष्टव्यं। भवन्तः ग्रन्थम् अवलोकयन्तु भवन्तः, अत्र महान् अन्वयस्य आवश्यकता वर्तते। अहं पठामि ग्रन्थं। यदा मे द्रोणादीनां वृत्तिः तदा तस्य मेयस्य व्रीहादेः अनेकत्वेन तस्य मेयस्य व्रीहादेः अनेकत्वेन परिमाणमात्रपरत्वे तदबोधेन च द्रष्टव्यः ग्रन्थः। परिमाणमात्रपरत्वे तदबोधेन पुनः लिखति व्यभिचारात् मेयस्य नीतोपस्थितकत्वाभावात् अप्रातिपदिकार्थत्वात् असिद्धौ कर्म व्युत्पत्त्या प्रमेयार्थकं परिमाणग्रहणं कैयटेन यदुक्तम् इति वाच्यं न वाच्यम्। इदानीं द्रष्टव्यम्। तस्य अनेकत्वेन इत्यस्य कुत्र अन्वयः? तस्य मने द्रोणादिपदस्य यदा मे वृत्तिः तदा वृत्त्या उपस्थितस्य मेयस्य व्रीहादेः अनेकस्य कुत्र अन्वयः? एतस्य अनेकस्य अन्वयः व्यभिचारात्, अनेकत्वेन व्यभिचारात्। तर्हि अनेकत्वेन इत्यस्य अन्वयः व्यभिचारात्, अनेकत्वेन व्यभिचारात्। यदि सूत्रस्थं परिमाणपदं परिच्छेदकपरः करणव्युत्पत्त्या तदा अबोधेन तदा मेयस्य बोधो न भविष्यति। अन्वयः द्रष्टव्यः। केवलं ग्रन्थस्य हार्दं कथयामि। यदि परिमाणशब्दः परिमेयपरः तदा परिमेयस्य अनेकस्य सत्त्वात् सर्वत्र व्यभिचारः। यदि परिमाणशब्दः परिच्छेदकपरः परिमाणपरः परिच्छेदकपरः तदा अबोधेन कस्य बोधः? मेयस्य बोधः। तो यदि परिमाणशब्दः परिच्छेदकपरः तदा मेयस्य बोधो न भवति। यदि परिमाणशब्दः परिमेयपरः तदा मेयस्य बोधः, किन्तु मेयस्य अनेकस्य सत्त्वेन व्यभिचारः। यदि व्यभिचारः तदा नीतोपस्थितकत्वं नास्ति, अतः प्रातिपदिकार्थत्वं नास्ति। अतः प्रातिपदिकार्थत्वाभावे प्रथमा प्रातिपदिकार्थमात्रे प्रथमा इति वाक्येन द्रोणशब्दात् प्रथमा न प्राप्ता। अतः कर्म व्युत्पत्त्या तदर्थं परिमाणग्रहणं कर्म व्युत्पत्त्या अर्थात् परिमाणग्रहण सामर्थ्यात् परिमेयस्य परिमेये व्यभिचारस्य सत्त्वेपि तत्र प्रथमा भविष्यति, तदर्थं परिमाणग्रहणं कर्तव्यम् इति कैयटेन यदुक्तं तत् नागेशः कथयति समीचीनं नास्ति। कथं न समीचीनं? तदा नागेशः कथयति कैयटः इदानीं प्रष्टव्यः। कैयटः प्रष्टव्यः कथं? द्रोणो व्रीहिः इत्यत्र द्रोणपदस्य द्रोणाखारी आढकम् इत्यत्र द्रोणपदस्य परिमेय वृत्तिः परिमेयस्य अनेकस्य सत्त्वे व्यभिचारात् अप्रातिपदिकार्थत्वात् प्रथमा न प्राप्ता आसीत्, तदर्थं तावत् परिमाणग्रहणमासीत्। किन्तु इदानीं कैयटः प्रष्टव्यः सिंहो माणवकः इत्यत्र सिंहशब्दस्य यदा सादृश्येन सिंहशब्दः लक्षणया माणवकादिपरः सादृश्येन सादृश्याख्य संबंधेन सिंह शब्दस्य माणवकादेः तावद् लक्षणया बोधः सिंह शब्दात् तदा माणवकादेः अनेकस्य सत्त्वात् सिंह शब्देन क्वचित् माणवकः बुध्यते, सिंह शब्देन लक्षणया क्वचित् बालकः बुध्यते, सिंह शब्देन क्वचित् अन्यः अर्थः बुध्यते। यथा द्रोण शब्देन क्वचित् गोधूमः बोध्यते, द्रोण शब्देन क्वचित् व्रीहिः बुध्यते, तथैव अत्रापि सिंहो माणवकः इत्यत्रापि स्वसादृश्य संबंधेन सादृश्याख्य संबंधेन सिंह शब्देन क्वचित् माणवकः क्वचित् बालकः क्वचित् कश्चिदन्यः। अतः माणवकाद्यर्थस्य अनेकस्य सत्त्वात् सिंह शब्दादपि प्रथमा न प्राप्ता कैयटमते। तदर्थं किमपि ग्रहणं नास्ति। द्रोणसन्नात् प्रथमा सिद्ध्यर्थं तत्र तु परिमाणग्रहणमासीत्, भवद्भिः कर्मव्युत्पत्त्या तावत् प्रथमा सिद्धिः कृता। किन्तु सिंहो माणवकः, सिंहशब्देन नानार्थाः उपस्थिताः भवन्ति लक्षणया, क्वचित् माणवकः, क्वचित् बालकः, क्वचित् अन्यः। यथा द्रोणशब्दात् क्वचित् व्रीहिः, क्वचित् गोधूमः, क्वचित् चणकः। तत्र अनेकस्य सत्त्वात् प्रथमा नैयत्येन अर्थस्य उपस्थितेरभावात् प्रथमा न प्राप्ता आसीत्, तदर्थं भवद्भिरुपायः कृतः, परिमाणपदस्य ग्रहणं कृतम्। अत्र उपायो नास्ति। सिंहो माणवकः, अत्र कः उपायः? सिंहशब्दात् प्रथमा न प्राप्ता, यतोहि सिंहशब्देन नाना अर्थाः उपस्थिताः भवन्ति, नाना अर्थेषु उपस्थितेषु सत्सु सर्वत्र व्यभिचारः, व्यभिचारात् प्रथमा न प्राप्ता, तदर्थं कश्चन उपायः सूत्रे नास्ति। यथा कैयटः सिंहो माणवकः इत्यत्र प्रथमा करिष्यते, तदा द्रोणशब्दात् अपि परिमीये वृत्तिः इत्यस्मिन् पक्षे प्रथमा भविष्यति। यदि अत्र न क्रियते, यदि एतस्य सिंहो माणवकः इत्यस्य वाक्यस्य साधुत्वं यथा क्रियते, सिंहो माणवकः इत्यस्य साधुत्वं कैयटः कथं करोति? कथयति पदे लक्षणा प्रातिपदिकात् प्रथमा, तर्हि शक्यार्थमादाय प्रथमा करिष्यते यथा पूर्वमुक्तं। यदि सिंहो माणवकः इत्यत्र लक्ष्यार्थाः नाना भवन्ति, किन्तु शक्यार्थमादाय आदौ प्रथमा करिष्यते, प्रथमोत्पत्त्यनन्तरं लक्षणा क्रियते। तथैव द्रोणशब्दस्य परिमेय वृत्तिः इत्यत्रापि यदि परिमेयपदा परिमेय वृत्तिर्भविष्यति, तत्तु लक्षणया कर्म व्युत्पत्त्या भविष्यति, लक्षणया भविष्यति परिमेय वृत्तिः। यदि लक्षणया भविष्यति तर्हि लक्षणया तत्रापि सा शक्यार्थमादाय प्रथमा भविष्यति, तदनन्तरं लक्षणा परिमेय भविष्यति व्रीह्यादौ। तो यथा सिंहो माणवकः इत्यस्य साधुत्वं तथा द्रोणो व्रीहि इत्यस्यापि साधुत्वं लक्षणया भविष्यति, तदर्थं परिमाणग्रहणं न, ग्रहणम् असाधु कैयटमते। तर्हि अतएव कथयति सिंहो माणवकः इत्यस्य असिद्ध्यापत्ते। कस्य मते? कैयटमते। यतोहि सिंहशब्देन लक्षणया नानार्थाः उपस्थिताः भवन्ति, तथैव द्रोणो व्रीहिः, द्रोणपदस्य यदा परिमेये वृत्तिः मने लक्षणा क्रियते तदा द्रोणशब्देन नानार्थाः लक्षणया भविष्यन्ति। अतः यथा सिंहशब्दात् शक्यार्थमादाय प्रथमा लक्षणा तु सुबन्ते पदे, तथैव द्रोणशब्दात् शक्यार्थमादाय प्रथमा लक्षणा तु द्रोणः इति सुबन्ते पदे, उभयत्रापि तद्वद् भविष्यति, तदर्थं परिमाणग्रहणं न कार्यम् असिद्ध्यापत्ते। तदवद् अस्यापि सिद्धेः, यथा सिंहो माणवकः तदवत् सिंहो माणवकः इतिवत्, यथा सिंहो माणवकः इत्यस्य वाक्यस्य साधुत्वं पदे लक्षणा शक्यार्थे च प्रथमा इति पक्षमाश्रित्य प्रातिपदिके तावत् प्रथमा पदे तावत् लक्षणा प्रथमोत्पत्त्यनन्तरम् अन्तरङ्गत्वात् प्रथमा आगमिष्यति इति यथा साध्यते सिंहो माणवकः तथा द्रोणो व्रीहि इत्यत्रापि भविष्यति, तदर्थं परिमाणग्रहणं न कार्यम्। अतः कैयटेन परिमाणग्रहणस्य यत् प्रयोजनम् उक्तं तत् प्रयोजनम् असाधु। किञ्च नागेशः कथयति नियमांश निवेशे प्रमाणमेव नास्ति। मीमांसा कः? नीतोपस्थितकः प्रातिपदिकार्थः। यदि नीतोपस्थितकः प्रातिपदिकार्थः स्वीक्रियते तदैव अयं दोषः द्रोणशब्दात्, यदा द्रोणशब्दस्य परिमेये वृत्तिः नानाविधा परिमेया तदा नैयत्येन कस्यचिदर्थस्य भानात् प्रथमा न स्यात् इति एतत् सर्वं कस्मिन् पक्षे आगतं? मीमांसनिवेशे आगतं। किन्तु मीमांसनिवेशे किमपि प्रमाणं नास्ति, प्रत्युत दोषः। यदि नीतोपस्थितकः प्रातिपदिकार्थः अङ्गीक्रियते तर्हि नानार्थकेभ्यः हर्यादिशब्देभ्यः प्रथमा नैव सिद्ध्या, तत्र दोषः। यतोहि कश्चनपि अर्थः हरिशब्दात् नैयत्येन न भासते। नानार्थकः यत्र हरिशब्दः वर्तते, क्वचित् इन्द्रे शक्तिः, क्वचित् वानरे शक्तिः, क्वचित् अन्यत्र शक्तिः, तर्हि हरिशब्दस्य नाना अर्थेषु शक्तिः, तदा कश्चनपि अर्थः हरिशब्देन नैयत्येन न भासते। चालनीयन्यायेन सर्वत्र व्यभिचारः, तत्र दोषः। नानार्थकेभ्यः हरिशब्देभ्यः प्रथमा नैव प्राप्ता, अतः मीमांसनिवेशे किमपि प्रमाणं नास्ति। अतः नीतोपस्थितकः प्रातिपदिकार्थः अयं पक्षः नाङ्गीकर्तव्यः। अपि तु अत्र दोषः, तत्र मीमांसनिवेशे कः दोषः आसीत् एतत् सर्वं पूर्वं प्रतिपादितं कि मीमांसनिवेशे किमपि प्रमाणं नास्ति, प्रत्युत दोषः। अपि तु प्रातिपदिकार्थः सत्ता इति ग्रन्थेन साकं विरोधः। दीक्षितात् पूर्वं ये केचन ग्रन्थाः अभूवन् तेषु तैः तत्तद्ग्रन्थैः साकं दीक्षितस्य विरोधः। दीक्षितातिरिक्तं मीमांसे केषाञ्चिदाचार्याणां प्रवेशो नास्ति, केवलं दीक्षितः एकाकी एव एवं वदति निहितोपस्थित का प्रातिपदिकार्थः। अतः नागेशः कथयति दीक्षितमतं समीचीनं नास्ति, प्रत्युद्दोषः। अतः मीमांस निवेशे मानाभावाच्च। किञ्च पुनः नागेशभट्टः परिमाणमात्रे प्रथमा इति एतस्मिन् विषये स्वकीयं मतम् उपस्थाप्य वचनमात्रे प्रथमा इत्यस्मिन् विषये दीक्षितातिरिक्तं किमप्यपूर्वम् इदानीं प्रतिपादयति नागेशः। दीक्षितेन किं प्रतिपादितमासीत् तदतिरिक्तम् अत्र किं प्रतिपादयिष्यते नागेशेन, भवन्तः सावधानेन सर्वे शृण्वन्तु। दीक्षितेन किं प्रतिपादितं वचनमात्रे प्रथमा अस्माभिः पूर्वं प्रतिपादितं। यद् उक्तार्थानां प्रयोगः इति न्यायेन एकः द्वौ बहवः इत्यत्र प्रथमा न स्यात्, अतः उक्तार्थानां न्यायस्य बाधः। अनन्वितविभक्तिकल्पनापेक्षया अनुवादविभक्तिर्ज्याय्या ज्यायसी इति एतस्य न्यायस्य तावद् ज्ञापनं। दुर्बद्धं सुबद्धं भवति एतस्य बोधः। वचनग्रहणसामर्थ्यात् सर्वं क्रियते इति दीक्षितस्य तात्पर्यं तत्र अल्पीयसा शब्देन इदानीम् अस्माभिरुच्यते, पूर्वम् अस्माभिः प्रतिपादितम्। इदानीं नागेशं मतम्, इदानीं नागेशस्य मतम् इदानीम् अस्माभिः प्रतिपाद्यते। नागेशः कथयति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इत्यस्मिन् सूत्रे वचनग्रहणं किमर्थं, वचनमात्रे प्रथमा इत्यस्य प्रयोजनं किमस्ति। तदा नागेशः स्वयं कथयति एकः द्वौ इत्यादि प्रथमा सिद्धये वचनग्रहणम् इति शेखरस्य पङ्क्तिः। एकः द्वौ इत्यादि, एकः द्वौ बहवः, एकः द्वौ इत्यादि सिद्धये, अत्र पदत्वसिद्धये प्रथमा आगच्छेत्, एकः द्वौ बहवः इत्यत्र पदत्वसिद्धिः स्यात्, तदर्थं वचनग्रहणं। यदि वचनग्रहणं न स्यात् तर्हि एकः द्वौ बहवः इत्यत्र प्रथमा कथं न स्यात्? एक शब्दात्, द्वि शब्दात्, बहु शब्दात् प्रथमा नैव आगच्छेत् कथम्? यतोहि प्रथमं नागेशेन प्रयोजनं दत्तम्, एकः द्वौ बहवः इत्यत्र पदत्वसिद्ध्यर्थं प्रथमा आगच्छेत्, तदर्थं वचनग्रहणं। किन्तु वचनग्रहणाभावे प्रथमा कथं नागच्छति? तदा कथयति अन्यथा। द्रष्टव्यः ग्रन्थः, महान् अत्र क्लेशः ग्रन्थे। यतोहि एकदा अहं काश्यां क्वचित् शास्त्रार्थे तावत् संलग्नो अभवम्। तस्मिन् शास्त्रार्थे अनधीताधिकारे मदीयं प्रवचनमासीत्। बहूनि दिनानि मया यापितानि अनधीताधिकारे, तत्र एकहोरापर्यन्तं स्वकीयं व्याख्यानं मया तत्र तस्मिन् तावत् शास्त्रार्थसन्दर्भे व्याख्यानं दत्तं। तस्यां शास्त्रार्थसभायां काश्याम् अनेके विद्वांसः तावत् अत्र उपस्थिताः तावत् बभूव। इदानीं केचन सन्ति, केचन नैव सन्ति। कैश्चिद् विदुषा अहं पृष्टः यद् भवतां सम्प्रदाये प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र अनभीते इत्यस्य अधिकारः आगच्छति न वा इति कैश्चित् काशीस्थैः विद्वद्भिः तावद् एवं पृष्टः। मम सम्प्रदाये मया उक्तं मदीयः कश्चन सम्प्रदायो नास्ति, अस्माकं सम्प्रदायः अस्ति कः? अस्माकं गुरवः। तैरुक्तं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यस्मिन् सूत्रे अनभीते इत्यस्य अधिकारः नागच्छति फलाभावात् इति मम सम्प्रदायः। तैरुक्तं भवद्भिः सम्यक् प्रतिपादितम्। अन्वीते यदि अन्वीतस्य अधिकार, अन्वीते सूत्रस्य अधिकारः प्रातिपदिकार सूत्रे नागच्छति, किन्तु शेखरे लिखितम् अन्वीते इत्यस्य अधिकारः, तर्हि शेखरस्य समन्वयः भवतां सम्प्रदाये कथं भवति? तैः विद्वद्भिः उक्तं। मया उक्तं यथावसरम् अहं प्रतिपादयिष्यामि। यतोहि इदानीम् अनभीताधिकारः अस्माभिः प्रतिपाद्यते, कालः अल्पः वर्तते, अधिकः कालः प्रतिपादनस्य नास्ति, अतः यथावसरम् अहं प्रतिपादयिष्यामि। इदानीं भवतां समक्षम् अवसरः प्राप्तः यत् शेखरग्रन्थे अनभीते इत्यस्य अधिकारः आगच्छति इत्युक्तं, किन्तु सम्प्रदाये तावत् अनभीते सूत्रस्य अधिकारः प्रातिपदिकसूत्रे नागच्छति, कथं? फलाभावात्। तत्र सम्प्रदायस्य शेखरेण साकं समन्वयः सम्प्रदायस्य कथं कर्तव्यः इति तावत् अस्माभिः इदानीं प्रतिपादयिष्यते। इदानीं श्रोतव्यः। संक्षेपेण इदानीम् अहं वदामि, यतोहि मम यन्त्रे तावद् कश्चन क्लेशः दृश्यते, यतोहि चार्ज् नास्ति, ऊर्जा नास्ति अत्र। तथापि यावत् पर्यन्तं चलति तावदहं वच्मि। तर्हि नागेशः किं कथयति श्रोतव्यः। अन्यथा, अन्यथा इत्यस्य अर्थः वचनग्रहणाभावे। यदि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे वचनग्रहणं न क्रियते तदा किं भविष्यति? एतत् सूत्रोपस्थित अनभिहिताधिकारे इत्यस्य द्रष्टव्यं। ग्रन्थकारः किं कथयति? एतत् सूत्रोपस्थित, एतत् पदेन किं ग्राह्यं? प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यस्मिन् सूत्रे उपस्थितस्य अनभिहिते इत्याकारकस्य सूत्रस्य एतत् सूत्रोपस्थित अनभिहिते इत्यस्य अत्र फलाभावात्। अनभिहिते सूत्रम् आगच्छति, अस्मिन् सूत्रे एतस्य विनियोगः, किन्तु कुत्र एतस्य अन्वयः? यदि अनभिहिते सूत्रम् आगच्छति तर्हि कुत्र अन्वयः? यदि उच्यते अनभिहिते प्रातिपदिकार्थे प्रथमा, यदि अनभिहिते इति सूत्रम् आगच्छति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे, तदा नागेशः कथयति एतस्य अन्वयः कुत्र कर्तव्यः? यदि एतस्य अन्वयः प्रातिपदिकार्थे क्रियते तदा अस्य अयमर्थः स्यात् अनभिहिते प्रातिपदिकार्थे प्रथमा। यदि अनभिहिते प्रातिपदिकार्थे प्रथमा तदा वक्तव्यम् अनभिहिते इति विशेषणं किमर्थं? क्वचित् अभिहिता प्रातिपदिकार्थः अस्ति चेत् तदा तत्र प्रथमा नागच्छेत्, तदा विशेषणं तदेव सार्थकं यदि व्यावर्तयति। तर्हि अनभिहिते प्रातिपदिकार्थे इति कथनेन अभिहिते प्रातिपदिकार्थे प्रथमा न स्यात्, अभिहित प्रातिपदिकार्थस्य व्यावृत्तिः यथा स्यात्। किन्तु अनभिहिता प्रातिपदिकार्थः क्वचित् अस्त्येव नहि, सर्वत्रापि प्रातिपदिकेन प्रातिपदिकार्थः अभिहिता एव। यदि क्वचित् अनभिहितः मिलेत् तदा अनभिहिते इति कथनेन अभिहितस्य व्यावृत्तिः स्यात्। अतएव फलं नास्ति। कथं? व्यावर्त्याभावात्। अनभिहिते प्रातिपदिकार्थे इति कथनेन सर्वत्र अभिहिता एव प्रातिपदिकार्थः मिलति। प्रातिपदिकार्थः प्रातिपदिकेन अभिहिता, विभक्तिस्तु अनुवादिका। यदि प्रातिपदिक शब्देनैव प्रातिपदिकार्थस्य सर्वत्र केनापि तिङ्कृतद्धित समासादिना, एवमपि वक्तव्यम्, अभिहितः प्रातिपदिकार्थ अनभिहितः प्रातिपदिकार्थः न क्वचित् मिलिष्यति। कथं? प्रातिपदिकार्थस्य अन्येन प्रातिपदिकातिरिक्तेन अन्येन केनचित् तिङ्कृतद्धित समासादिना अभिधानाभावेन नहि प्रातिपदिकार्थः केनापि उच्यते। अतः प्रातिपदिकार्थस्य अन्येन केनचित् प्रत्ययेन अभिधानाभावेन अभिहितः प्रातिपदिकार्थः न क्वचित् मिलिष्यति। अतः व्यावर्त्यस्य अलाभः, व्यावर्त्यस्य अलाभे अनभिहिते इति विशेषणं व्यर्थं व्यावर्त्याभावात्। तस्मात् असम्बन्धः। कस्य सम्बन्धः? अनभिहिते इति सूत्रस्य असम्बन्धः प्रातिपदिकार्थे। अतएव ग्रन्थकारः कथयति अत्र सूत्रे फलाभावात् अनभिहिते इति सूत्रं न गच्छति फलाभावात्। यदि फलाभावात् इदं सूत्रं न गच्छति, कथं प्रातिपदिकार्थस्य अन्येन विधानाभावेन व्यावर्त्यालाभः, व्यावर्त्यस्य अलाभः, तर्हि व्यावर्त्यालाभात् तद् असम्बन्धः इति आस्थेयः। तद् असम्बन्धः मने अनभिहिते सूत्रस्य एतत् सूत्रे असम्बन्धः इति आस्थेयः। किन्तु अग्रे नागेशः किं कथयति? फलाभावात् एतद् एकवाक्यतापन्न संख्यावाक्यान्वयित्वेन इति कथयति। एतद् एकवाक्यतापन्नं यत् संख्यावाक्यं तस्मिन् संख्यावाक्ये अनभिहिताधिकारः अन्वयी। अतः अनभिहिताधिकारस्य प्रातिपदिकार्थमात्रे प्रथमा इत्यस्मिन् वाक्ये यत् संख्यावाक्यम् आगच्छति तस्मिन् वाक्ये अनभिहिताधिकारस्य अन्वये। तदन्वयित्वेन एक द्वि एकः द्वौ बहवः इत्यत्र अप्राप्तेः विभक् प्रथमायाः अप्राप्तेः वचनग्रहणं। किन्तु एतद् विस्फोरणीयं। कथं संख्यावाक्यं किमस्ति? प्रातिपदिकार्थमात्रे किं संख्यावाक्यं? जस्मिन् संख्यावाक्ये अनभीते इत्यस्य अन्वयः अनभीते इति एतद् सूत्रे एकवाक्यतापन्न अनभीते इति संख्यावाक्यान्वयी संख्यावाक्येन साकम् अनभीते इत्यस्य अन्वयः कर्तव्यः। द्रष्टव्यं प्रातिपदिकार्थमात्रे प्रथमा इति वाक्यं वर्तते। एतस्मिन् वाक्ये संख्यावाक्यम् आगच्छति। कीदृशं संख्यावाक्यं? द्वयोकयोर्द्विवचनैकवचने इति वाक्यम् इति संख्यावाक्यं। तो द्वयोकयोर्द्विवचनैकवचने इति संख्यावाक्यम्। एतस्य संख्यावाक्यस्य कुत्र अन्वयः? प्रातिपदिकार्थे प्रथमा इत्यत्र अन्वयः। तर्हि प्रातिपदिकार्थगत एकत्वविवक्षायां, प्रातिपदिकार्थगत द्वित्वविवक्षायां, प्रातिपदिकार्थगत बहुत्वविवक्षायां प्रथमाया एकवचनं द्विवचनं बहुवचनं संख्यावाक्यस्य अन्वयः भवति। तो एकत्वस्य द्वित्वस्य बहुत्वस्य अन्वयः प्रातिपदिकार्थमात्रे भवति। तर्हि प्रातिपदिकार्थमात्रे द्वयोकयोर्द्विवचनैकवचने इति वाक्यद्वयं। तर्हि प्रातिपदिकार्थमात्रे प्रथमा इत्यस्मिन् वाक्ये समागतं यद् द्वयोकयोर्द्विवचनैकवचने इत्याकारकं संख्यावाक्यं, तस्मिन् संख्यावाक्ये अनभीते इत्यस्य अन्वयः। यदि अनभीते इत्यस्य अन्वयः तदा कीदृशं वाक्यं भविष्यति? तर्हि अनभीते अनभीत एकत्व विवक्षायां प्रातिपदिकार्थगत अनभिहित एकत्व विवक्षायां, प्रातिपदिकार्थगत अनभिहित द्वित्व विवक्षायां, प्रातिपदिकार्थगत अनभिहित बहुत्व विवक्षायां प्रथमा भवति। यदि प्रातिपदिकार्थगत संख्या अनभिहिते एकत्वस्य द्वित्वस्य बहुत्वस्य अनभिहिते प्रथमा भवति प्रातिपदिकार्थमात्रे, तदा एक शब्दात् प्रथमा न प्राप्ता। कथं? एक शब्देन एकत्व संख्या अभीता, भवद्भिः संख्यावाक्ये अनभीताधिकारस्य अन्वयः कृतः। प्रातिपदिकार्थगत अनभीते एकत्वे प्रथमा, प्रातिपदिकार्थगत अनभीते द्वित्वे प्रथमा। तर्हि अनभीत द्वित्व विशिष्टम् अनभीत एकत्व विशिष्टः अनभीत द्वित्व विशिष्टः यः प्रातिपदिकार्थः तस्मिन् प्रातिपदिकार्थमात्रे प्रथमा। एवं भूते वाक्यार्थे जाते एक शब्दात् प्रथमा, द्वि शब्दात् द्वितीय औ इति विभक्तिः प्रथमा न प्राप्ता। कथम्? अनभीतम् एकत्वम् एक शब्देनास्ति, अनभीतं द्वित्वं द्वि शब्देनास्ति। कथं? द्वि शब्देन द्वित्वस्य उक्तत्वात्, एक शब्देन एकत्वस्य उक्तत्वात्। तर्हि एकत्व द्वित्वादेः सर्वत्र अनभीतं न मिलति, सर्वत्र अभीतं प्रकृत्या अभीतं मिलति। अतः तद अप्राप्तेः प्रथमायाः एक शब्दात् द्वि शब्दात् बहुशब्दात् अप्राप्तिः, अतः वचनग्रहणम्, अतएव वचनग्रहणं कर्तव्यमिति। वचनग्रहणं कृतं। वचनग्रहणे कृते किं भविष्यति? वचनग्रहण सामर्थ्यात् अत्र एक शब्दात् एकत्वस्य उक्तेपि प्रथमा स्यात्। यदि तत्रापि उक्तेपि प्रथमा स्यात् वचनग्रहण सामर्थ्यात्, तदा अनभीताधिकारस्य किं प्रयोजनम्? अनभीताधिकारः आगच्छति, आगतेपि प्रथमा उक्ते भवति, तर्हि न संख्यावाक्ये तस्य प्रयोजनं, न प्रातिपदिकार्थमात्रे तस्य प्रयोजनम्। अतः सर्वथा फलाभावेन सर्वत्र प्रथमा भविष्यत्येव। फला न मात्र ग्रहणेन संख्याया व्यावृत्ति, अन्यथा रामौ इत्यत्र रामः प्रथमा नैव आगच्छेत्। अतः संख्यावाक्ये प्रातिपदिकार्थवाक्ये अनभीताधिकारः नागच्छति इति मम संप्रदायः, गुरूणां संप्रदायः। अतः इदानीं गुरुसंप्रदायं स्मृत्वा अत्रैव विरमामि। धन्यवादाः, नमस्काराः। भगवन्तं विश्वनाथं भवानी जानीम अन्नपूर्णां च अहं वारं वारं प्रार्थये यद्विद्यायाः संस्कारः पुनः पुनः आगच्छेत्, काश्यां वासः शतां संगः वारं वारं भवेत् इति भगवन्तं सम्प्रार्थ अद्यैव अहं विरमामि। धन्यवादः।